श्री नटेश सहस्रनाम स्तोत्रम पूर्वपीठिका। यस्मात् सर्वं समुत्पन्नं चराचरमिदं जगत् इदं नमो नटेशाय तस्मै कारुण्यमूर्तये। ओम कैलासशिखरे रम्ये रत्नसिंहासने स्थितं शङ्करं करुणामूर्तिं प्रणम्य परया मुदा विनयावनता भूत्वा पप्रच्छ परमेश्वरी। भगवन् भव सर्वज्ञ भवतापहराव्यय त्वत्तः श्रुतं मया देव सर्वं नाम सहस्रकं। नटेशस्य तु नामानि न श्रुतानि मया प्रभो असकृत् प्रार्थितोऽपि त्वं न तत्कथितवानसि। इदानीं कृपया शम्भो वद वाञ्छाभिपूर्तये। श्रीशिव उवाच साधु साधु महादेवि पृष्टं सर्वजगद्धितं पुरा नारायणः श्रीमान् लोकरक्षापरायणः। क्षीराब्धौ सुचिरं कालं साम्बमूर्तिधरं शिवं माम् एकाग्रेण चित्तेन ध्यायन् न्यवसदच्युतः। तपसा तस्य सन्तुष्टः प्रसन्नोऽहं कृपावशात्। ध्यानात् समुत्थितो विष्णुर्लक्ष्म्या मां पर्यपूजयत्। तुष्टावविविधैः स्तोत्रैर्वेदवेदान्तसंहितैः वरं वरय हे वत्स यदिष्टं मनसि स्थितं तत्ते दास्यामि न चिरात् इत्युक्तः कमलेक्षणः। प्राह मां परया भक्त्या वरं दास्यसि चेत् प्रभो रक्षार्थं सर्वजगतामसुराणां क्षयाय च सार्वात्म्ययोगसिद्ध्यर्थं मन्त्रमेकं ममादिश। इति सम्प्रार्थितस्तेन माधवेनाहमम्बिके सञ्चिन्त्यानुत्तमं स्तोत्रं सर्वेषां सर्वसिद्धिदं। नटेशनाम साहस्रमुक्तवानस्मि विष्णवे तेन जित्वा सुरान् सर्वान् ररक्ष सकलं जगत्। सार्वात्म्ययोगसिद्धिं च प्राप्तवानम्बुजेक्षणः तदेव प्रार्थयस्यद्य नाम साहस्रमम्बिके। पठनान्मननात्तस्य नृत्तं दर्शयति प्रभुः सर्वपापहरं पुण्यं सर्वरक्षाकरं नृणां सर्वैश्वर्यप्रदं सर्वसिद्धिदं मुक्तिदं परं वक्ष्यामि शृणु हे देवि नाम साहस्रमुत्तमम्। सहस्रनाम स्तोत्रम्। ओम अस्य श्री नटेश सहस्रनाम स्तोत्रमाला महामन्त्रस्य सदाशिव ऋषिः महाविराट् छन्दः श्रीमन्नटेशो देवता। ध्यानं ध्यायेत् कोटिरविप्रभं त्रिनयनं शीतांशुगङ्गाधरं दक्षाङ्घ्रिस्थितवामकुञ्जितपदं शार्दूलचर्माम्बरं बह्निं डोलकराभयं डमरुकं वामे स्थितां श्यामलां कल्हारं दधतीं प्रलम्बितकरां देवीं सभेशं भजे। ओम लं पृथिव्यात्मकम् इत्यादिना पंचपूजा। श्रीशिव उवाच श्रीशिवः श्रीशिवानाथः श्रीमान् श्रीपतिपूजितः शिवङ्करः शिवतरः शिष्टहृष्टः शिवागमः अखण्डानन्दचिद्रूपः परमानन्दताण्डवः अपस्मृतिन्यस्तपादः कृत्तिवासाः कृपाकरः
कालीवादप्रियः कालः कालातीतः कलाधरः कालनेता कालहन्ता कालचक्रप्रवर्तकः कालज्ञः कामदः कान्तः कामारिः कामपालकः कल्याणमूर्तिः कल्याणी रमणः कमलेक्षणः कालकण्ठः कालकालः कालकूटविशासनः कृतज्ञः कृतिसारज्ञः कृशानुः कृष्णपिङ्गलः करिचर्माम्बरधरः कपाली कलुषापहः कपालमालाभरणः कंकालः कलिनाशनः कैलासवासी कामेशः कविः कपटवर्जितः कमनीयः कलानाथशेखरः कम्बुकन्धरः कन्दर्पकोटिसदृशः कपर्दी कमलाननः कराब्जधृतकालाग्निः कदम्बकुसुमारुणः कमनीयनिजानन्दमुद्राञ्चितकराम्बुजः स्फुरड्डमरुनिध्वान निर्जिताम्भोदिनिस्वनः उद्दण्डताण्डवश्चण्ड ऊर्ध्वताण्डवपण्डितः सव्यताण्डवसम्पन्नो महाताण्डववैभवः ब्रह्माण्डकाण्डविस्फोटमहाप्रलयताण्डवः महोग्रताण्डवाभिज्ञः परिभ्रमणताण्डवः नन्दिनाट्यप्रियो नन्दीनटेशो नटवेशभृत् कालिकानाट्यरसिको निशानटननिश्चलः बृङ्गिनाट्यप्रमाणज्ञो भ्रमरायितनाट्यकृत् वियदादिजगत्स्रष्टा विविधानन्ददायकः विकाररहितो विष्णुर्विराडीशो विराण्मयः विराड्हृदयपद्मस्थो विधिर्विश्वाधिको विभुः वीरभद्रो विशालाक्षो विष्णुबाणो विशाम्पतिः विद्यानिधिर्विरूपाक्षो विश्वयोनिर्वृषध्वजः विरूपो विश्वदिग्व्यापी वीतशोको विरोचनः व्योमकेशो व्योममूर्तिर्व्योमाकारो व्ययाकृतिः व्याघ्रपादप्रियो व्याघ्रचर्मधृद्व्याधिनाशनः व्याकृतो व्यापृतो व्यापी व्याप्य साक्षी विशारदः व्यामोहनाशनो व्यासो व्याख्यामुद्रालसत्करः वरदो वामनो वन्द्यो वरिष्ठो वज्रवर्मभृत् वेदवेद्यो वेदरूपो वेदवेदान्तवित्तमः वेदार्थविद्वेदयोनिः वेदांगो वेदसंस्तुतः वैकुण्ठवल्लभो अवर्ष्यो वैश्वानरविलोचनः समस्तभुवनव्यापी समृद्धः सततोदितः सूक्ष्मात् सूक्ष्मतरः सूर्यः सूक्ष्मस्थूलविवर्जितः जह्नुकन्याधरो जन्मजरामृत्युनिवारकः शूरसेनः शुभाकारः शुभ्रमूर्तिः शुचिस्मितः अनर्घरत्नखचितकिरीटो निकटे स्थितः सुधारूपः सुराध्यक्षः सुभ्रूः सुखघनः सुधीः भद्रो भद्रप्रदो भद्रवाहनो भक्तवत्सलः भगनेत्रहरो भर्गो भवग्नो भक्तिमान् निधिः अरुणः शरणः शर्वः शरण्यः शर्मदः शिवः पवित्रः परमोदारः परमापन्निवारकः सनातनः समः सत्यः सत्यवादी समृद्धिदः धन्वी धनादिपो धन्यो धर्मगोप्ता धराधिपः
तरुणस्तारकस्ताम्रस्तरिष्णुस्तत्त्वबोधकः राजराजेश्वरो रम्यो रात्रिञ्चरविनाशनः गह्वरेष्ठो गणाधीशो गणेशो गतिवर्जितः पतञ्जलिप्राणनाथः परापरविवर्जितः परमात्मा परञ्ज्योतिः परमेष्ठी परात्परः नारसिंहो नगाध्यक्षो नादान्तो नादवर्जितः नमदानं ददो नम्यो नगराजनिकेतनः दैव्योऽभिषक्प्रमाणज्ञो ब्रह्मण्यो ब्राह्मणात्मकः कृताकृतः कृशः कृष्णः शान्तिदः शरभाकृतिः ब्रह्मविद्याप्रदो ब्रह्मा बृहद्गर्भो बृहस्पतिः सद्यो जातः सदाराध्यः सामगः सामसंस्तुतः अघोरोद्भुतचारित्र आनन्दवपुरग्रणीः सर्वविद्यानामीशान ईश्वराणामधीश्वरः सर्वार्थः सर्वधातुष्टः सर्वशास्त्रार्थसम्मतः सर्वज्ञः सर्वदस्थाणुः सर्वेशः समरप्रियः जनार्दनो जगत्स्वामी जन्मकर्मनिवारकः मोचको मोहविच्छेत्ता मोदनीयो महाप्रभुः व्युप्तकेशो विविशदो विश्वक्सेनो विशोधकः सहस्राक्षः सहस्राङ्घ्रिः सहस्रवदनाम्बुजः सहस्राक्षार्चितः सम्राट् सन्धाता सम्पदालयः बभ्रुर्बहुविधाकारो बलप्रमथनो बली मनोभर्ता मनोगम्यो मननैकपरायणः उदासीन उपद्रष्टा मौनगम्यो मुनीश्वरः अमानी मदनो मन्युः अमानो मानदो मनुः यशस्वी यजमानात्मा यज्ञभुग्यजनप्रियः मीढुष्टमो मृगधरो मृकण्डुतनयप्रियः पुरुहूतः पुरद्वेषी पुरत्रयविहारवान् पुण्यः पुमान् पुरिषयः पूषा पूर्णः पुरातनः शयनः शन्तमः शान्तः शासकः श्यामलाप्रियः भावज्ञो बन्धविच्छेत्ता भावातीतो अभयङ्करः मनीषी मनुजाधीशो मिथ्याप्रत्ययनाशनः निरञ्जनो नित्यशुद्धो नित्यबुद्धो निराश्रयः निर्विकल्पो निरालम्बो निर्विकारो निरामयः निरङ्कुशो निराधारो निरपायो निरत्ययः गुहाशयो गुणातीतो गुरुमूर्तिर्गुहप्रियः प्रमाणं प्रणवः प्राज्ञः प्राणदः प्राणनायकः सूत्रात्मा सुलभः स्वच्छः सुदूरः सुन्दराननः कपालमालालङ्कारः कालान्तकवपुर्धरः दुराराध्यो दुराधर्षो दुष्टदूरो दुरासदः दुर्विज्ञेयो दुराचारनाशनो दुर्मदान्तकः सर्वेश्वरः सर्वसाक्षी सर्वात्मा साक्षिवर्जितः सर्वद्वन्द्वक्षयकरः
सर्वापद्विनिवारकः सर्वप्रियतमः सर्वदारिद्र्यक्लेशनाशनः द्रष्टा दर्शयिता दान्तो दक्षिणामूर्तिरूपभृत् दक्षाध्वरहरो दक्षो दहरस्थो दयानिधिः समदृष्टिः सत्यकामः सनकादिमुनिस्तुतः पतिः पञ्चत्वनिर्मुक्तः पञ्चकृत्यपरायणः पञ्चयज्ञप्रियः पञ्चप्राणाधिपतिरव्ययः पञ्चभूतप्रभुः पञ्चपूजासन्तुष्टमानसः विघ्नेश्वरो विघ्नहन्ता शक्तिपाणिशरोद्भवः गूढो गुह्यतमो गोप्यो गोरक्षी गणसेवितः सुव्रतः सत्यसङ्कल्पः स्वसंवेद्यः सुखावहः योगगम्यो योगनिष्ठो योगानन्दो युधिष्ठिरः तत्त्वावबोधस्तत्त्वेषः तत्त्वभावस्तपोनिधिः अक्षरस्त्र्यक्षरस्त्र्यक्षः पक्षपातविवर्जितः मणिभद्रार्चितो मान्यो मायावी मान्त्रिको महान् कुठारभृत् कुलाद्रीशः कुञ्चितैकपदाम्बुजः यक्षराड्यज्ञफलदो यज्ञमूर्तिर्यशस्करः सिद्धेशः सिद्धिजनकः सिद्धान्तः सिद्धवैभवः रविमण्डलमध्यस्थो रजोगुणविवर्जितः वह्निमण्डलमध्यस्थो वर्षीयान्वरुणेश्वरः सोममण्डलमध्यस्थः सोमः सौम्यः सुहृद्वरः दक्षिणाग्निर्गार्हपत्यो दमनो दमनान्तकः चतुर्वक्त्रश्चक्रधरः पञ्चवक्त्रः परं तपः विश्वस्यायतनो वर्यो वन्दारुजनवत्सलः गायत्रीवल्लभो गार्ग्यो गायकानुग्रहोन्मुखः अनन्तरूप एकात्मा स्वस्तरुर्व्याहृतिस्वधा स्वाहारूपो वसुमनाः वटुकक्षेत्रपालकः श्राव्यः शत्रुहरः शूली श्रुतिस्मृतिविधायकः अप्रमेयो प्रथिरतः प्रद्युम्नः परमेश्वरः अनुत्तमो ह्युदासीनो मुक्तिदो मुदिताननः ऊर्ध्वरेता ऊर्ध्वपादः प्रौढनर्तनलम्पटः महामायो महाग्रासो महावीर्यो महाभुजः महानन्दो महास्कन्दो महेन्द्रो महसाम्निधिः भ्राजिष्णुर्भावनागम्यः भ्रान्तिज्ञानविनाशनः महर्दिर्महिमाधारो महासेन गुरुर्महः सर्वदृक् सर्वभृत्सर्गः सर्वहृत्कोशसंस्थितः दीर्घपिङ्गजटाजूटो दीर्घबाहुर्दिगम्बरः संयद्वामः संयमीन्द्रः संशयच्छित् सहस्रदृक् हेतुदृष्टान्तनिर्मुक्तो हेतुर्हेरम्बजन्मभूः हेलाविनिर्मितजगद् हेमश्मश्रुर्हिरण्मयः सकृद्विभातः संवेत्ता सदसत्कोटिवर्जितः स्वात्मस्थः स्वायुधः स्वामी स्वानन्यस्वांशिताखिलः रातिर्दातिश्चतुष्पादः
स्वात्मबन्धहरः स्वभूः वशीवरेण्यो विततो वज्रभृद् वरुणात्मजः चैतन्यश्चिदद्वैतः चिन्मात्रश्चित्सभाधिपः भूमा भूतपतिर्भव्यो भूर्भुवो व्याहृतिप्रियः वाच्यवाचकनिर्मुक्तो वागीशो वागगोचरः वेदान्तकृत्तुर्यपादो वैद्युतः सुकृतोद्भवः अशुभक्षयकृज्योतिः अनाकाशो ह्यलेपकः आप्तकामोऽनुमन्तात्मकामो भिन्नो अननुर्हरः अस्नेहः सङ्गनिर्मुक्तो अह्रस्वो अदीर्घो अविशेषकः स्वच्छन्दः स्वच्छसंवित्तिरन्वेष्टव्यो श्रुतो अमृतः अपरोक्षो अव्रणो अलिङ्गो अविद्वेष्टा प्रेमसागरः ज्ञानलिङ्गो गतिर्ज्ञानी ज्ञानगम्यो वभासकः शुद्धस्फटिकसङ्काशः श्रुतिप्रस्तुतवैभवः हिरण्यबाहुः सेनानी हरिकेशो दिशां पतिः सस्पिञ्जरः पशुपतिः त्विषीमान् अध्वनां पतिः बभ्लुषो भगवान् भव्यो विव्याधी विगतज्वरः अन्नानां पतिरत्युग्रो हरिकेशोद्वयाकृतिः पुष्ठानां पतिरव्यग्रो भवहेतुर्जगत्पतिः आततावी महारुद्रः क्षेत्राणामधिपोक्षयः सूतः सदस्पतिः सूरिरहन्त्यो वनपो वरः रोहितस्थपतिर्वृक्षपतिर्मन्त्री च वाणिजः कक्षपश्च भुवन्तिश्च भवाक्यो वारिवस्कृतः ओषधीशः सतामीशः उच्चैर्घोषो विभीषणः पत्तीनामधिपः कृत्स्नवीतो धावन् ससत्वपः सहमानः सत्यधर्मा निव्याधिनियमो यमः आव्याधिपतिरादित्यः ककुभः कालकोविदः निषङ्गीषु धीमानिन्द्रः तस्कराणामधीश्वरः निचेरुकः परिचरो अरण्यानां पतिरद्भुतः सृकावीमुष्णतां नाथः पञ्चाशद्वर्णरूपभृत् नक्तञ्चरः प्रकृन्तानां पतिर्गिरिचरो गुरुः कुलुञ्चानां पतिः कूप्यो धन्वावी धनदाधिपः आतन्वानः शतानन्दः गुत्सो गुत्सपतिः सुरः व्रातो व्रातपतिर्विप्रो वरीयान् क्षुल्लकक्षमी बिल्मीवरूथी दुन्धुभ्य आहनन्यः प्रमर्शकः वृष्णुर्दूतस्तीक्ष्णदंष्ट्रः सुधन्वा सुलभः सुखी श्रुत्यः पथ्यः स्वतन्त्रस्थः काट्यो नीप्यः करोटिभृत् सूद्यः सरस्यो वैशन्तो नाद्यो अवट्यः प्रवर्षकः विद्युत्यो विशदो मेध्यो रेश्मियो वास्तुपो वसुः अग्रे वधोग्रे सम्पूज्यो हंतातारो मयो भवः मयस्करो महातीर्थ्यः कुल्यः पार्यः पदात्मकः शङ्गः प्रतरणो वार्यः फेण्यः शष्प्यः प्रवाहजः
मुनिरातार्य आलाद्य सिकत्यश्चात किं शिलः पुलस्त्य क्षयणो गृध्यो गोष्ठ्यो गोपरिपालकः शुष्क्यो हरित्यो लोप्यश्च सूर्म्यः पर्ण्यो अणिमाधिभूः पर्णशद्यः प्रत्यगात्मा प्रसन्नः परमोन्नतः शीघ्रियः शीभ्य आनन्दक्षयद्वीरः शरोक्षरः पाशीपातकसंहर्ता तीक्ष्णेषु स्तिमिरापहः वराभयप्रदो ब्रह्मपुच्छो ब्रह्मविदां वरः ब्रह्मविद्या गुरुर्गुह्यो गुह्यकैः समभिष्टुतः कृतान्तकृत्क्रियाधारः कृतीकृपणरक्षकः नैष्कर्म्यदो नवरसः त्रिस्थस्त्रिपुरभैरवः त्रिमात्रकस्त्रिवृद्रूपः तृतीयस्त्रिगुणातिगः त्रिधामा त्रिजगद्धेतुः त्रिकर्ता तिर्यगूर्ध्वगः प्रपञ्चोपशमो नाम रूपद्वयविवर्जितः प्रकृतीशः प्रतिष्ठाता प्रभवः प्रमथः प्रथी सुनिश्चितार्थो राद्धान्तः तत्त्वमर्थस्तपोमयः हितः प्रमाता प्राग्वर्ती सर्वोपनिषदाशयः विशृङ्खलो वियध्येतुः विषमो विद्रुमप्रभः अखण्डबोधो खण्डात्मा घण्टामण्डलमण्डितः अनन्तशक्तिराचार्यः पुष्कलः सर्वपूरणः पुरजित्पूर्वजः पुष्पहासः पुण्यफलप्रदः ध्यानगम्यो ध्यातृरूपो ध्येयो धर्मविदां वरः अवशस्ववशस्थाणुरन्तर्यामी शतक्रतुः कूटस्थः कूर्मपीठस्थः कूष्माण्डग्रहमोचकः कूलङ्कषः कृपासिन्धुः कुशली कुङ्कुमेश्वरः गदाधरो गणस्वामी गरिष्ठस्तोमरायुधः जवनो जगदाधारो जमदग्निर्जराहरः जटाधरो मृताधारो मृतांशुरमृतोद्भवः विद्वत्तमो विदूरस्थो विश्रामो वेदनामयः चतुर्भुजः शततनुः शमिताखिलकौतुकः वौषट्कारो वषट्कारो हुंकारः फट्करः पटुः ब्रह्मिष्ठो ब्रह्मसूत्रार्थो ब्रह्मज्ञो ब्रह्मचेतनः गायको गरुडारूढो गजासुरविमर्दनः गर्वितो गगनावासो ग्रन्थित्रयविभेदनः भूतमुक्तावलीतन्तुः भूतपूर्वो भुजङ्गभृत् अतर्क्यः सुकरः सूरः सत्तामात्रः सदाशिवः शक्तिपातकरः शक्तः शाश्वतश्रेयसां निधिः अजीर्णः सुकुमारोऽन्यः पारदर्शी पुरन्दरः अनावरणविज्ञानो निर्विभागो विभावसुः विज्ञानमात्रो विरजाः विरामो विबुधाश्रयः विदग्धमुग्धवेषाढ्यो विश्वातीतो विशोकदः मायानाट्यविनोदज्ञो मायानटनशिक्षकः मायानाटककृन्मायी मायायन्त्रविमोचकः वृद्धिक्षयविनिर्मुक्तो विद्योतो विश्ववञ्चकः कालात्मा कालिकानाथः कार्कोटकविभूषणः
षडूर्मिरहितस्थव्यः षड्गुणैश्वर्यदायकः षडाधारगतः सांख्यः षडक्षरसमाश्रयः अनिर्देश्यो निलोगम्यो अविक्रियो अमोघवैभवः हेयादेयविनिर्मुक्तो हेलाकलितताण्डवः अपर्यन्ति अपरिच्छेद्यो अगोचरो ऋग्विमोचकः निरंशो निगमानन्दो निरानन्दो निदानभूः आदिभूतो महाभूतस्वेच्छाकलितविग्रहः निस्पन्दः प्रत्यगानन्दो निर्निमेषो निरन्तरः प्रबुद्धः परमोदारः परमानन्दसागरः संवत्सरः कलापूर्णः सुरासुरनमस्कृतः निर्वाणदो निर्वृतिस्थो निर्वैरो निरुपाधिकः आभास्वरः परं तत्त्वमादिमः पेशलः पविः संशान्तः सर्वसङ्कल्पः संसदीशः सदोदितः भावाभावविनिर्मुक्तो भारूपो भावितो भरः सर्वातीतः सारतरः साम्बः सारस्वतप्रदः सर्वकृत् सर्वभृत् सर्वमयः सत्त्वावलम्बकः केवलः केशवः केलीकरः केवलनायकः इच्छानिच्छाविरहितो विहारी वीर्यवर्धनः विजिगत्सो विगतभीः विपिपासो विभावनः विश्रान्तिभूर्विवसनो विघ्नहर्ता विशोधकः वीरप्रियो वीतभयो विन्द्यदर्पविनाशनः वेतालनटनप्रीतो वेतण्डत्वकृताम्बरः वेलातिलङ्गिकरुणो विलासी विक्रमोन्नतः वैराग्यशेवधिर्विश्वभोक्ता सर्वोर्ध्वसंस्थितः महाकर्ता महाभोक्ता महासंविन्मयो मधुः मनोवचोभिरग्राह्यो महाबिलकृतालयः अनहङ्कृतिरच्छेद्यः स्वानन्दैकघनाकृतिः संवर्ताग्न्युदरः सर्वान्तरस्थः सर्वदुर्ग्रहः सम्पन्नः संक्रमः सत्री संधाता सकलोर्जितः संप्रवृद्धः सन्निकृष्टः संविमृष्टः समग्रदृक् संयमस्थः संहृतिस्थः संप्रविष्टः समुत्सुकः संप्रहृष्टः सन्निविष्टः संस्पृष्टः संप्रमर्दनः सूत्रभूतः स्वप्रकाशः समशीलः सदादयः सत्त्वसंस्थः सुषुप्तिस्थः सुतल्पः सत्स्वरूपगः संकल्पोल्लासनिर्मुक्तः समनीरागचेतनः आदित्यवर्णः संज्योतिः सम्यग्दर्शनतत्परः महातात्पर्यनिलयः प्रत्यग्ब्रह्मैक्यनिश्चयः प्रपञ्चोल्लासनिर्मुक्तः प्रत्यक्षः प्रतिभात्मकः प्रवेगः प्रमदार्धाङ्गः प्रणर्तनपरायणः योगयोनिर्यथाभूतो यक्षगन्धर्ववन्दितः जटिलश्चटुलापाङ्गो महानटनलम्पटः पाटलांशुः पटुतरः पारिजातद्रुमूलगः पापाटवी बृहद्भानुः भानुमत्कोटिकोटिभः
कोटिकन्दर्प सौभाग्य सुन्दरो मधुरस्मितः लास्यामृताब्धिलहरी पूर्णेन्दुः पुण्यगोचरः रुद्राक्षशृङ्मया कल्पः कल्हारकिरणद्युतिः अमूल्यमणिसम्भास्वत् फणीन्द्रकरकङ्कणः शिशक्तिलोचनानन्दकन्दलः कुन्दपाण्डुरः अगम्य महिमाम्बोधिर् अनौपम्य यशोनिधिः चिदानन्दनटाधीशः चित्केवलवपुर्धरः सिदेकरससम्पूर्णः श्रीशिवः श्रीमहेश्वरः इति ते कथितं देवि नटराजस्य सुन्दरम् नाम्नां सहस्रमत्यन्तं गोप्यं नेदं प्रकाशयेत् सर्वसिद्धिकरं पुण्यं सर्वविद्याविवर्धनम् सम्पत्प्रदमिदं नृणाम् सर्वापद्घ्नम् अघापहम् अभिचारप्रयोगादिमहाकृत्यानिवारणम् अपस्मारमहाव्याधि ज्वरकुष्ठादिनाशनम् अत्युत्पातभयक्षोभ क्षुद्रशान्तिदकारणम् कूष्माण्डरुद्रवेताळ शाकिन्यादिभयापहम् स्मरणादेव जन्तूनां ब्रह्महत्यादिनाशनम् अस्मात्परतरं स्तोत्रं नास्ति लोकत्रयेऽम्बिके एतन्नाम सहस्रस्य पठनात् सकृदेव हि महापातकयुक्तोऽपि शिवसायुज्यमाप्नुयात् प्रयोगलक्षणं वक्ष्ये शृणु शैलसुतेऽधुना पञ्चम्याम् अथवा अष्टम्यां दशम्यां वा विशेषतः स्नात्वा शुभासने स्थित्वा ध्यायन् श्रीनटनायकं प्रजपेद्द्वादशावृत्त्या सर्वान् कामान् लभेन्नरः आर्द्रायां प्रातरारभ्य नटराजस्य सन्निधौ आशायां प्रजपेदेतत् एवं संवत्सरत्रयम् तस्य भक्तस्य देवेशो नटनं दर्शयेत् प्रभुः बिल्ववृक्षस्य निकटे त्रिवारं प्रजपेदिदम् षड्भिर्मासैर्महैश्वर्यं लभते न चिरान्नरः अनेन स्तोत्रराजेन मन्त्रितं भस्म धारयेत् भस्मावलोकनान् मृत्युर्वश्यो भवति तत्क्षणात् सलिलं प्राशयेद्धीमान् मन्त्रेणानेन मन्त्रितम् सर्वविद्यामयो भूत्वा व्याकरोत्यश्रुतादिकम् नाटकादिमहाग्रन्थं कुरुते नात्र संशयः चतुर्थ्यं तं समुच्चार्य नामैकैकं ततो जपेत् पञ्चाक्षरं तथा नाम्नां सहस्रं प्रजपेत् क्रमात् एवं त्रिवारं मासानाम् अष्टाविंशतिके गते निग्रहानुग्रहौ कर्तुं शक्तिरस्योपजायते नाम्नावादौ तथान्ते च पञ्चाक्षरमहामनुं जप्त्वा मध्यस्थितं नाम निर्ममोऽन्तं सदा सकृत् चतुर्थ्यं तं जपेद्विद्वान् त्रिवर्षं च त्रिमासकैः अणिमादिमहासिद्धिरचिरात् प्राप्नुयाद्ध्रुवम् सर्वेष्वपि च लोकेषु सिद्धः
ಸಂವಿಚರೇನ್ನರಃ ಲಕ್ಷ್ಮೀಬೀಜದ್ವಯಕ್ಷಿಪ್ತಮಾದ್ಯಂ ತನ್ನಾಮ ಯಃ ಶಿವೇ ವಾಂಛಿತಂ ಶ್ರಿಯಮಾಪ್ನೋತಿ ಸತ್ಯಮುಕ್ತಂ ವರಾನನೆ ಹೃಲ್ಲೇಖಾಮಂತ್ರ ಸಂಯುಕ್ತಂ ಪೂರ್ವವತ್ ಸಂಯುತಂ ಜಪೇತ್ ಯೋಗಸಿದ್ಧಿರ್ಭವೇತ್ ತಸ್ಯ ತ್ರಿಚತುಃ ಪಂಚವತ್ಸರೈಃ ಕಿಮತ್ರ ಬಹುನೋಕ್ತೇನ ಯಾ ಸಿದ್ಧಿರಭೀಪ್ಸಿತಾ ತಾಂ ಸಿದ್ಧಿಂ ಲಭೇನ್ಮರ್ತ್ಯಃ ಸತ್ಯಮೇವ ಮಯೋದಿತಂ ಕಂಠದಗ್ನ ಜಲೇ ಸ್ಥಿತ್ವಾ ತ್ರಿವಾರಂ ಪ್ರಜಪೇದಿದಂ ರಿಪೂನ್ ಉಚ್ಚಾಟಯೇತ್ ಶೀಘ್ರಂ ಏಕೇನೈವ ದಿನೇನ ಸಹ ದಕ್ಷಿಣಾಭಿಮುಖೋ ಭೂತ್ವಾ ಧೃತ್ವಾರ್ದ್ರವಸನಂ ಶುಚಿಃ ಶತ್ರುನಾಮ ಸಮುಚ್ಚಾರ್ಯ ಮಾರಯೇತಿ ಪದಾಂತಿಕಂ ಪಠೇದಿದಂ ಸ್ತವಂ ಕ್ರೋಧಾತ್ ಸಪ್ತಕೃತ್ವಸ್ತ್ರಿಭಿರ್ದಿನೈಃ ಸರಿಪುರ್ಮೃತ್ಯುಗೇಹಸ್ಯ ಧ್ರುವಮಾತಿಥ್ಯಭಾಗ್ ಭವೇತ್ ಹರಿದ್ರಾಯಾ ನಟಾದೀಶಂ ಕೃತ್ವಾ ಪ್ರಾಣಾನ್ ಪ್ರತಿಷ್ಠಿಪೇತ್ ಪೀತಪುಷ್ಪೈಃ ಸಮಭ್ಯರ್ಚ್ಯ ಸ್ತೋತ್ರಮೇತಜ್ಜಪೇನ್ನರಃ ಸ್ತಂಭಯೇತ್ ಸಕಲಾನ್ ಲೋಕಾನ್ ಕಿಮಿಹ ಕ್ಷುದ್ರಮಾನುಷಾನ್ ಆಕರ್ಷಣಾಯ ಸರ್ವೇಷಾಂ ಉತ್ತರಾಭಿಮುಖೋ ಜಪೇತ್ ವಾಂಛಿತಾಯೋಷಿತಃ ಸರ್ವಾಃ ತಥಾ ಲೋಕಾಂತರಸ್ಥಿತಾಃ ಯಕ್ಷಾಶ್ಚ ಕಿನ್ನರಾಶ್ಚಾಪಿ ರಾಜಾನೋ ವಶಮಾಪ್ನುಯುಃ ಕುಂಭಸ್ಥಿತಂ ಜಲಂ ಸ್ಪೃಷ್ಟ್ವಾ ತ್ರಿವಾರಂ ಪ್ರಜಪೇದಿದಂ ಮಹಾಗ್ರಹ ಗಣಗ್ರಸ್ತಾನ್ ಅಭಿಷೇಕಂ ಚಕಾರಯೇತ್ ಜಲಸ್ಪರ್ಶನ ಮಾತ್ರೇಣ ಮುಚ್ಯತೆ ಚ ಗ್ರಹಾಧಿಭಿಃ ಕಿಮತ್ರ ಬಹುನೋಕ್ತೇನ ಸಿದ್ಧ್ಯಂತಿ ಅಖಿಲ ಸಿದ್ಧಯಃ ಸಾಕ್ಷಾನ್ನಟೇಶ್ವರೋ ದೇವೋ ವಶ್ಯೋ ಭವತಿ ತಕ್ಷಣಾತ್ ಅಸ್ಮಾತ್ ಪರತರಾ ಸಿದ್ಧಿಃ का वास्ति कथय प्रिये निष्कामस्याचिरादेव ब्रह्मज्ञानम् अवाप्यते तस्मात् सर्वप्रयत्नेन यतिभिर्ब्रह्मचारिभिः वनस्थैश्च गृहस्थैश्च सर्वैर्जप्यं प्रयत्नतः नित्यकर्मवदेवेदं स्तोत्रं जप्यं सदादरात् ब्रह्मादयोऽपि यन्नाम पाठस्यैव प्रसादतः सृष्टिस्थित्यन्तकर्तारो जगतां चिरजीविनः यदिदं मुनयः सर्वे हयग्रीवादयः पुरा पठित्वा परमां सिद्धिं पुनरावृत्तिवर्जितां प्रापिरे तदिदं स्तोत्रं पठ त्वमपि शैलजे अस्मात् परतरं वेद्यं नास्ति सत्यं मयोदितम् इत्याकाशभैरवकल्पे प्रत्यक्षसिद्धिप्रदे उमामहेश्वरसंवादे पञ्चविंशतिमूर्तिप्रकरणे तत्त्वातीत श्रीचिदम्बरनटेश्वर सहस्रनाम स्तोत्रमाला महामन्त्रोपदेशो नाम 59तमोऽध्यायः।